हिमालयकृतं शिवस्तोत्रम् हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णु परिपालकः त्वं शिवः शिवदो अनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत् प्रीतिः तद्रूपं विवर्षित सूर्यस्तं सृष्टिजनक आधार सर्वतेजसां सोमत्वं सस्यपाता च सततं सितरश्मिनां वायुस्तं वरुणस्तं च त्वमग्निः सर्वदाहकः इन्द्रस्तं देवराजस्य कालो मृत्युर्मस्तता मृत्युञ्जयो मृत्युः कालकालो यमान्तकः वेदस्तं वेदकर्ता च वेदाङ्गपारगः विदुषां जनकस्त्वं च विदुषी विदुषां गुरुः मंत्रस्तं हि जपस्तं हि तपस्तं तत्फलप्रद वाक्तं वाग्देवी त्वं तत्कर्ता तद्गुरु स्वयं अहो सरस्वती बीजं कतस्त्वां स्तोतुमिहेश्वरः इति मुक्त्वा शैलेन्द्रस्तुत्वा पदाम्बुजं तत्रोवास तमामोद्य चावरुहाय पिशाचिव स्तोत्रमे मन्त्रमहापुण्यं त्रिसन्ध्यं यः पठे नर मुच्यते सर्वपापेभ्यो भये च भवानवे। लभते पुत्रं मासमेकं पठेत यदि भार्याहीनो लभेत भार्यां सुशीला सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवं राजभ्रष्टो लभेत राजं शङ्करस्य प्रसादतः कारागारे शमशाने च शत्रुगस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नोपोते विषादने रणमध्ये महाभीते हिंसजन्तु समन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः इति श्रीब्रह्मवैवर्त महापुराणे हिमालयकृतं शिवस्तोत्रं सम्पूर्णम्।